നമസ്തേ പ്രിയ പ്രേക്ഷകാः സമൃദ്ധി വാർത്താः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी दशवर्षकालं LDF दलभरणकाले धनऋणदातुः किफ्बीति धनकार्यसङ्घस्य सेवन आवश्यकता अस्ति वा न वा इति पठनार्थं नवकेरळसर्वकारः विदग्धसमितिं निश्चिकाय भूतपूर्व IAS उद्योगस्था श्रीमत्याः सुधापिळ्ळयाः नेतृत्वे एव पञ्चाङ्गसमितिः ससूक्ष्मं पठित्वा त्रिमासाभ्यन्तरे सर्वकारं प्रति निर्णयं कर्तुमेव केरळसर्वकारनिर्देशः। किफ्बी संघस्य प्रवर्तनं केरळसर्वकारस्य हिताय अवर्तत। विदेशात् मसाला बोण्ड् द्वारा सम्पादितवित्तसञ्चयस्य नष्टम् अजायत। किफ्बी संघस्य विभवसमाहरणे प्रवर्तने च शोधनायाः आवश्यकता अस्ति प्रभृतीनि कार्याणि एव पठनविषये आगच्छेत्। फेडरल बैंक पूर्वप्रबन्धनिर्देशकः मुख्यनिर्वहण अधिकारी च श्रीमान् श्याम श्रीनिवासन महोदयः, चार्टर्ड अकाउंटेंट भूतपूर्व अध्यक्षः श्री निगेश विगम्डे, CAG भूतपूर्व निवेशिका श्रीमती शुभलक्ष्मी नारायण, केंद्र सर्वकार भूतपूर्व राजस्व सविदः डॉक्टर श्री तरुण बजाज च पठनसमित्याः अंगानि। उत्तरप्रदेश राज्ये वक्फ बोर्ड स्थापनेषु सञ्जातानि क्रमविरुद्धप्रवर्तनानि वित्तापहरणानि च मुख्यमन्त्रिणा श्री आदित्ययोगी महोदयेन अन्वेष्टुं निर्णयः करणीयः इति उत्तरप्रदेश राज्य मुस्लिं जमाअते देशीय अध्यक्षः श्री मौलाना शहाबुद्दीन महोदयः अभ्यर्थयति स्म। सुन्नी केंद्र वक्फ संघस्य तद्वद् शिया वक्फ संघस्य च प्रशासनकाले कृत क्रमविरुद्धनिर्णयाः वक्फ स्थावरवस्तूनां क्रयाः च उन्नततले अन्वेषणार्थमेव जमाअते इस्लामी संघस्य आवश्यकता। रामक्षेत्र वित्तापहरणात् परम् अत्यन्तं गौरवतरं भवति एषः विषयः इति सः प्रास्तौत्। दरिद्र मुसल्मान् जनतायाः निरालम्बानां बालानां च कृते भूमयः एव अनधिकृतरीत्या विक्रीताः सन्ति इति सः आरोपणं करोति। धन्यवादः।